मम भाषणम् अन्ते भवतु इति चिन्तितवान्। किमर्थमित्युक्ते संस्कृतं श्रुत्वा असंस्कृतं न श्रोतव्यम्। संस्कृत अनन्तरम् असंस्कृतं न भवति इत्युक्ते इतरभाषाः असंस्कृताः इति मम उद्देशः न, किन्तु सर्वभाषाः संस्कृतभाषाः एव इत्यपि निवेदनं कर्तव्यम्। आङ्ग्लभाषापि संस्कृतभाषा एव। प्रथमं देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति। पशवः द्रष्टारः मनुष्याः। अतः मनुष्यरूपपशुः वाचं गृहीत्वा देवीं वाचं देवद्वारा गृहीत्वा स्वस्य मनुष्यस्य मनुष्यत्वं साधयति, देवतात्वमपि साधयति। अतः तादृशी वाक् अस्माकं मनुष्याणाम् उपलब्धा। अहम् अत्र प्रत्येकशः प्रथमं धन्यवादं समर्पयामि, यतः मया सह न परिचिताः तथापि अतीव प्रेम कृतवन्तः, एतत् पुरस्कारस्य अर्हतां चिन्तितवन्तः ते अत्र वर्तन्ते। वेदगिरिमहाशयः, अहं यादगिरी इति न वदामि, यतः यादशब्दः संस्कृतः न भवति। वेदशब्द एव संस्कृतः, यादशब्दः वेदस्य अनुसरणम्। अतः यापचट्टु वेपचट्टु यापचट्टु इति उदाहरणं दत्तवान्। अतः तेलङ्गाणाप्रान्ते विशेषेण वेकारः याकारः भवति। अतः यादगिरिः न वेदगिरिः। अतः अहं वेदगिरिं प्रथमं नमस्करोमि। एवमेव रव्वा श्रीहरिमहाशयस्य तु परिचयः मम वर्तते, सहाध्यायित्वं वर्तते, किन्तु रमेशस्य मम कः सम्बन्धः? किन्तु पितुः आत्मा एव पुत्रः इति कृत्वा, आत्मा वै पुत्रनामासि इति शास्त्रानुसारेण पितुः ये ये अंशाः सन्ति, याः भावनाः सन्ति, ताः भावनाः सर्वाः अपि पूजितवान् पुत्रः रमेशः। तत्कुटुम्बसभ्याश्च सर्वेपि माम् अत्र सम्मान अर्हतां कल्पयित्वा निश्चितवन्तः अत्र सम्मानाय। एतत् साधारणविषयः न। धनस्य कृते दानस्य आत्मीयः भवतु इति एकं चिन्तनं भवति, किन्तु धनदानार्थम् आत्मीयः न। यः योग्यः भवतु सः एव इति। अहं गुञ्जी वेङ्कटरमणं वेङ्कटरत्नं महोदयमपि अहम् अभिनन्दामि, नमस्करोमि च। सः गुञ्जी वेङ्कटरत्नं महोदयः न, कुञ्ची वेङ्कटरत्नं महोदयः। संस्कृते पदानि सर्वाणि तेलुगु भाषायाम् अन्यभाषायां च भिन्नभिन्नरूपपरिवर्तनं प्राप्नुवन्ति। अतः कुञ्ची वेङ्कटरमणः कुञ्ची द्वारा सर्वं लिखति विज्ञानसर्वस्वम्, अतः सः गुञ्जी वेङ्कटरत्नः अभवत्। तत्र गच्छति अत्र गच्छति उपविशति उत्तिष्ठति एवं रीत्या कुञ्चीः कृत्वा कृत्वा विज्ञानसर्वस्वं स्थापितवान्। अतः तस्य कृतेपि अहं प्रणामाञ्जलिं समर्पयामि। एवमेव मम पुत्री अपि आगतवती, एवं बान्धवाः आगताः, मित्राणि आगताः। विशेषेण बालशेखरः मम परिचयं सर्वं वेदगिरये अर्पितवान्। एतत् तस्य कृतेपि धन्यवादं समर्पयामि। एवं सद्गुण अस्माकं विद्यार्थिनी न भवति, किन्तु संस्कृतद्वारा अनुबन्धिनी। अस्माकं विद्यार्थिनी द्वारा मम विषयं सम्यक् ज्ञात्वा समीरजया सः एतत् सम्मानपत्रं लिखितवती। एतत् सम्मानस्य योग्यता मम अस्ति वा न वा इति अनालोच्य शिष्याः लिखन्ति। अतः तथैव अनालोच्य शिष्या
समीरजा या वर्तते तस्याः सहकारं स्वीकृत्य एषा अशिष्यापि समीरजा शिष्या प्रशिष्या अतः एषापि लिखितवती। एवमत्र छात्राः बालकाः बालिकाः इदानीं संस्कृतज्ञानार्थं संस्कृतवर्धनार्थं प्रयत्नं कुर्वन्ति। तान् सर्वान् अहं बालान् अभिनन्दामि। आगामिकाले बहवः श्रीहरयः भवन्तु। आगामिकाले बहवः वेङ्कटरत्नमहोदयाः भवन्तु। आगामिकाले शलाका रघुनाथशर्माणः भवन्तु। भारतस्य देशस्य हितार्थम् इति प्रथमं बालानपि अहम् अभिनन्दामि। इदानीम् एवं रीत्या अत्र उपस्थिताः बहवः दर्शकः वेङ्कटेश्वरः अपि अत्र उपस्थितः, तस्य महोदयस्य शिष्यः। अहं वेङ्कटेश्वरं प्रार्थयामि, महोदय अस्माकमपि एकं चलनचित्रं स्वप्नचलनचित्रमस्ति। तत् नूतनचलनचित्रं न, कालिदासरचितस्य शाकुन्तलस्य अस्माकं भाषया बहवः अनुवादनाटकानि सर्वाणि अभवन्, किन्तु मम एकं सङ्कल्पचित्रं वर्तते, सङ्कल्पचलनचित्रं। तत् शाकुन्तलं यथा तथं कालिदासवचनेन द्रष्टव्यं सर्वैः इति। अतः तस्य सङ्कल्पस्य पूरणं करोतु इति। अत्र अधिकारी अस्माकं आगच्छति दामोदरः राजनरसिंहः इति अहं चिन्तितवान्, नास्ति। किन्तु दामोदरराजनरसिंहं सर्वेषु अहम् अस्ति इति चिन्तयित्वा, राजनरसिंहः अस्माकं वेदाद्रिनरसिंहः एव, अतः सः वेदाद्रिनरसिंहः अत्र आगतः इति चिन्तयित्वा अस्माकं हृदयभावं वयं प्रकटयामः, स्थापयामः। किमित्युक्ते, हे दामोदर राजराज नरसिंह आरोग्यवैद्याधिकृत सत्सांकेतिक विज्ञ भारत महाविज्ञान संवर्धक इति तस्य संबोधनम्। अतः श्रीमन् संस्कृत भाषणं प्रति महाविद्यालयं कारय। संस्कृत भाषणं सर्वविद्यालयेषु भवेत्, एतद् अस्माकम् आगतानां सङ्कल्पः भवेत्। वयम् अल्पाः न, आगताः राजनरसिंहस्वरूपाः। वयं विद्यायां वैद्ये च सर्वत्र यदि संस्कृतं नास्ति कथं तेलुगु भाषणमपि भवति। अतः तेलुगु भाषणम् इत्युक्ते, तेलुगु भाषा इत्युक्ते भाषापदं संस्कृतपदं, भोजनमित्युक्ते भोजनमस्ति इत्युक्तवान् वेदगिरिमहोदयः, अतः भोजनमित्युक्ते संस्कृतं। स्नानं कृत्वा आगताः वयं सर्वेपि, स्नानं संस्कृतं, कुत्र संस्कृतं नास्ति। अतः संस्कृतभाषाद्वारा अस्माकं तेलुगु भाषणम् अभिवृद्धं साहित्यपूर्णम् अभवत्। यदि संस्कृतभाषा नास्ति तत् कथं साहित्यपूर्णं भवति। अतः महोदय कष्टं कल्पयामि वा, भवान् विश्वनाथसाहित्यपीठस्य अधिपः इति कृत्वा भवतः समीपे संस्कृतं न वदामि तर्हि कथं। विश्वनाथसत्यनारायणमहोदयः तेलुगुभाषां यथा प्रदीपितवान् तथा संस्कृतभाषामपि प्रदीपितवान्। अतः तदीयसाहित्यम् उभयमिश्रितं, नन्नयसाहित्यमपि उभयमिश्रितं, तिक्कनादीनां सर्वेषां साहित्यम्। आधुनिकसाहित्यम् अद्य जायते, श्वः नश्यति। तत्र कारणं किमित्युक्ते, असंस्कृतम् आधुनिकं साहित्यं जायते। अतः आधुनिकसाहित्यमपि उत्तमं साहित्यं भवतु इति अस्माकं सर्वेषामपि आशयः। उत्तमसाहित्यस्य साधनं किमित्युक्ते, संस्कृतगौरवं, मातृभाषागौरवम्। आङ्ग्लविषये श्रद्धा महती न कर्तव्या। सा आङ्ग्लभाषा कथञ्चित् भवति, उद्योगार्थं वा धनार्थं वा आङ्ग्लभाषा भवतु, किन्तु धर्मार्थं संस्कृत्यर्थम् अवश्यं भारतीयभाषासु एका एव संस्कृतभाषा, सा भवेत्। विश्वस्यापि कल्याणकरी भाषा। तत्र मतं नास्ति, वर्गः नास्ति, कुलं नास्ति, किमपि नास्ति। सर्वेषां प्रियं भवति,
सर्वेषां हितं भवति। पूर्वं भारतदेशे आगत्य सर्वेपि सर्वविषयान् ज्ञातवन्तः। इदानीं भारतदेशः आङ्ग्लभाषां पठित्वा विदेशे गमनार्थं गच्छति। युवता सर्वापि विदेशं गच्छति। एतत् दौर्भाग्यं न भवेत् भारतस्य इत्युक्ते पुनः संस्कृतं सर्वत्र व्यापनीयम् इति प्राथमिकं वचनम् उक्त्वा अहं सभायाः समापनं करोमि। आरम्भं न करोमि। मम भाषणस्य समापनं करोमि। पुनः आरम्भः इति न चिन्तयन्तु। अत्र श्रीरेड्डिः आगतः, पुनः आरम्भः क्रियते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। या सत्संस्कृति संप्रदाय जननी, या सर्वविद्या प्रसूः, या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता, या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते, सा भाषा द्युसदां सदा विजयताम् आचन्द्रतारारुणम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। भारतमातरम्। इति प्रणम्य श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। तत्र गुरुपरम्परायाम् अस्माकम् आचार्यरवा श्रीहरिः अपि अस्ति। अतः अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति कृत्वा अहम् अत्र किं पालयामि तं किमुक्तवान् इत्युक्ते संस्कृतभाषणं प्रति महाविद्यालयं कारय, त्वं संस्थापय संस्कृतज्ञम् अनिशं ह्यायुर्वेदं वेदिनं। संस्कृतज्ञः सर्वोऽपि आयुर्वेत्ता भवति। यदि आयुर्वेदविद्यायाः तस्य राजनरसिंहस्य भवत्स्वरूपस्य राजनरसिंहस्य अहं विज्ञापनं करोमि। यदि संस्कृतज्ञः सर्वोऽपि आयुर्वेदज्ञानार्थम् अर्हः इति निर्णयः क्रियते तर्हि आङ्ग्लवैद्यशतं त्यक्त्वा एकम् आयुर्वेदवैद्येन वयं सुखं जीवामः, मृतिरपि न भवति, अस्माकम् अमृतत्वं सिद्ध्यति। अतः एतादृशं गौरवं वर्तते अस्माकं संस्कृतविद्यायाः भाषायाः इत्युक्त्वा अहम् अत्र उपस्थितान् एतान् सर्वान् अहं नौमि। श्रीवेल्चाल सुकोण्डराय, संस्कृते कोण्डराय नास्ति किं करोमि, अतः कोण्डराय इति वदामि। श्रीवेल्चाल, वेल्चाल नास्ति, वेल्चाल, श्रीवेल्चाल सुकोण्डराय रमणः महोदयः आगच्छति इति मतवान्, किन्तु अस्माकं हृदये रमणः अस्ति, रमणाचार्यः। रमण श्रीमन् शलाकान्वय गतवान्, शलाका रघुनाथशर्मा महोदयः, शलाकान्वय श्रीरङ्गार्य महोदय अस्माकं ज्येष्ठाग्रजः, भवान् रङ्गाचार्यः, अतः भवतः कृते नमस्कारः। श्रीरङ्गार्य रमेश वत्स भवत्कृतेपि नमस्कारः। एवं हे मसन चन्नप्प आर्ष, आर्ष कविः इति तस्य बिरुदमपि अस्ति। अतः हे मसन चन्नप्प आर्ष वित् वेङ्कट, वेङ्कटेश्वरः अपि अत्रापि अस्ति। अत्र वेङ्कटेश्वरः कः अस्ति, गतवान्। अतः वेङ्कट
శ్రీరామార్య రాములు మహోదయ పిల్లల మరి రాములు శ్రీరామార్య सुरत्न वेंकटरत्न महोदय एवं पांडय कार्यकर्ता पांडय अतः पांडय रवावंश्याः हे रवावंश्याः रवावंश्याः इति वदन्ति रववंशः एव संस्कृत रवः भवतां प्राण आधारः अतः रवावंश्याः भवद्भ्यो नमः भवद्भ्यः सर्वेभ्यः अहं श्रोतृभ्यश्च शंकरनारायणादिभ्यः अस्माकं महोदयः तस्यापि महोदय सर्वे नामानि अतः सर्वेभ्यः नमस्कारः। अत्र माम् एवं लघुम् अहं लघुः अल्पः माम् एवं लघुम् आनयन्ति मनसा वाचा श्रिया दुर्बलम् अहं मनसा दुर्बलः वाचा दुर्बलः श्रियापि दुर्बलः माम् मानयन्ति माम् आनयन्ति अनन्तरं मानयन्ति च अतः अत्र माम् एवं लघु मानयन्ति लघु नाम शीघ्रं मानयन्ति अतः कथं मनसा मानयन्ति वचसा मानयन्ति श्रिया च 50 सहस्ररूप्यक दानमित्युक्ते सामान्य दानं न अति उत्तमं दानम् अतः अहमपि कृतज्ञतां वहामि महोदयः अपि कृतज्ञतां वहति तस्य पक्षेणापि अहं भवतां कृते धन्यवादान् समर्पयामि धनं दत्तवान् इति न पितुः धर्मं रक्षितवान् इति कृत्वा अतः पितुः धर्मः संस्कृतस्य प्रीतिः संस्कृतस्य वृद्धिः अतः तत् कृतवान् इति कृत्वा भवतः कृते भवत्कुटुम्बजनानां सर्वेषाम् अत्र आगतानां कृतेपि अहं नमस्करोमि भवतां सर्वेषामपि ऐकमत्यमस्ति इति कृत्वा मां तत्र निर्धारितवन्तः इतः परं बहवः मद्वत् भाषणं कुर्युः एवं शलाक रघुनाथ शर्मवत् वैदुष्यमपि कुर्युः तदा कस्य सत्कारः इति शिरोबाधा भवेत् भवताम् आगामी काले यथा शिरोबाधा भवेत् निर्णयार्थं तादृश संस्कृत संपत्तिः संस्कृत विज्ञान संपत्तिः पुनरपि वर्धताम् इति अहं प्रार्थयामि भगवन्तम् अहं च एवं रवा श्रीहरिश्च अतीव सामान्य सम्बन्धवन्तः वयं सर्वेपि तत्र रवा श्रीहरि महाशयः कंदाळै शठगोप सद्गुरु कृपा अस्माकं कंदाळै शठगोप रामानुजजीयर स्वामी रामानुजाचार्य स्वामिनः ये सन्ति तेषां सद्गुरूणां कृपापूर्णः अतः सद्गुरु कृपा एव आचार्यः आचिनोति च शास्त्रार्थान् आचार्ये स्थापयत्यपि स्वयं आचरते यस्तु तम् आचार्यं प्रचक्षते इति वदन्ति अतः रवा श्रीहरि महोदयः नाम्ना आचार्यः न क्रियया आचार्यः एवं सुधीः सम्यक् बुद्धिः महोदयः उक्तवान् श्रीरङ्गाचार्य महोदयः बाल्यप्रभृति सर्व मानानि प्राप्तवान् अवमानानि अपि मानानीव चिन्तनं कृतवान् कुत्रापि दोषदर्शनं न कृतवान् अतः तादृशः उत्तमपुरुषः सः आचार्य सुधीः पाणिनेः भाष्यार्थज्ञः पाणिनि महर्षेः भाष्यं यत् पतञ्जलि भाष्यं तदर्थं सम्यक् जानाति पाणिनेः व्याख्यायाः भाष्यस्य अध्ययनमेव कर्तव्यं पठितव्यं चेत् महाभाष्यं पठितव्यं यदि भोजनं कर्तव्यं चेत् किं कर्तव्यं भारतं श्रोतव्यं तेलुगु सूक्तिः वर्तते गारे भोक्तव्यमिति गारम् इत्युक्ते तत्र आगारं गारमिति वदामः खलु अतः आगारः नाम स्थानं गारः अपि स्थानमेव अतः सर्वरसस्थानं गारं
अतः तत् संस्कृतपदमेव तेलुगुपदं न। अतः गारं भोक्तव्यं, भारतं श्रोतव्यं, महाभाष्यं पठितव्यम् इति शास्त्रं वर्तते। अतः तत् महाभाष्य अर्थज्ञः उ जाशुवार्चनपरः, जाशुवायाः अर्चनं कृतवान् सः अनुवादरूपं साहित्यं निर्माय। एवं वाङ् निघण्टु श्रीवाङ् निघण्टुप्रदः, सम्यक् निघण्टुमपि दत्तवान्। एषः यथा निघण्टुं तस्य उपरि विज्ञानसर्वस्वं कृतवान्, तथा सः अपि विज्ञानसर्वस्वमिव निघण्टुं रचितवान्, तेलुगुनिघण्टुमपि कृतवान् सः। अस्मासु प्रियभावनः, अस्मासु अतीव प्रेमवान् रव्याश्रीहरिमहोदयः। द्रविडविश्वाध्यालयाधीडपि प्रेमा श्रीहरिः अस्मदीयवचनात् अस्मान् अतीव इच्छति। सः द्रविडकुलपतिः यदा जातः तदा अहं प्रार्थनं कृतवान्, हे महोदय एकवारं 5 निमेषकेषु अहं समापयामि, यतः सर्वेषां भोजने चिन्ता नास्ति किन्तु संस्कृतभोजने चिन्ता अस्ति। अतः संस्कृतभोजनात् विरम्य भौतिकभोजनार्थम् अहं प्रेषयामि। अतः कृपया सावधानमनस्काः भवन्तु। द्रविडविश्वविद्यालय अधीडपि प्रेमा श्रीहरिः अस्मदीयवचनात् अस्मान् अतीव इच्छति। गोवूरु संस्कृतग्रामः, संस्कृतस्थानं गोदावरीतीरम् आगच्छतु इति अहं प्रार्थनं कृतवान्। अतीव प्रेम्णा आगतः। एवं बहु कार्यक्रमेषु अस्मान् योजितवान्। एवं रीत्या अतीव विनयः, यथा गुरुषु विनयं प्रदर्शितवान् अस्मादृशेषु अपि तथैव शिष्यप्रायाः वयं। यतः अस्माकं कंदाडै रामानुजाचार्यः अस्माकं गुरुः, व्याकरणगुरुः। दैवात् श्रीहरिः अपि कंदाडै रामानुजाचार्यस्य सहाध्यायी। द्वौ अपि सह पठितवन्तौ। कंदाडै रामानुजाचार्यः अस्माकं गुरुः अभवत्, श्रीहरिः गुरुर्नाभवत्, तथापि गुरुसमः इति अस्माकं गौरवं बाल्ये एव आसीत् श्रीहरिविषये। एवम् अस्मान् अतीव इच्छति। अपि च एकं विज्ञापनं करोमि, विज्ञापनद्वयेन समापयामि, चिन्तां न कुर्मः। अस्मद्धार्दसतीर्थ्यः, अस्माकं हृदयसतीर्थ्यः सः, यस्य समीपे सः पठितवान् तस्य समीपे अहमपि पठितवान्। मद्गुरुः श्रीरङ्गाचार्यः, एवं रामाचार्यः, रामानुजाचार्यः, एवं ते सर्वेपि नामानि उक्तानि, अतः पुनः न वदामि। विशेषेण कोविल्कन्दाडै षठगोपरामानुजाचार्यः। एवं अपि च सद्गुरु सहाध्यायी, अस्माकं सद्गुरुः श्री कंदाडै रामानुजाचार्यस्य सहाध्यायी सः। प्रसन्नाननः, सर्वदापि प्रसन्नमुखः, मेधावी, मेधावान्, बुधाग्रगण्यः, बुधानां पंडितानाम् अग्रगण्यः, कविसृट्, कविराट् भवति किन्तु कवीन् सृजति सः, नूतनकवीन् उत्पादितवान् बहून् सः। एवं सौजन्य संस्कारदृक्, सौजन्यं संस्कारं च युगपत् मिश्रयित्वा सः पश्यति, तादृशः सः। सद्वैयाकरणः, सम्यक् वैयाकरणः सः। प्रसिद्धविनयः, तस्य स्वरूपमेव विनयस्वरूपं। श्रीः द्राविडाचार्यराट्, द्रविडभाषासु आचार्याः सर्वेपि इतः पूर्वं महोदय उक्तरीत्या द्रविडभाषा शलाकमहोदयः उक्तवान्, द्रविडभाषाजनाः सर्वेपि संस्कृतस्य द्वेषं कुर्वन्ति, किन्तु संस्कृतपण्डित एव द्रविडविश्वविद्यालयस्य कुलपतिरभवत्। तदा प्रभृति द्रविडाः सर्वेपि संस्कृतद्वेषं त्यक्तवन्तः। अतः इदानीं चेन्नै इत्यादिषु नगरेषु अपि संस्कृतभाषायाः अत्यन्तं व्याप्तिः भवति इदानीं।
तादृशः रव्वा श्रीहरि संस्कृतांध्र परिषत् सारस्वती राजतां तस्य परिषत् तस्य नाम्ना या परिषद् वर्तते सा राजताम् इति अहं विज्ञापयामि। इदानीं मम एका लघु विज्ञापना तेन अहं समापयामि। या संस्कारवती संस्कारवती का भाषा इत्युक्ते संस्कृतभाषैव, अन्याः भाषाः न, वैदेशिकभाषाः सुतरां न। या संस्कारवती ऋषिप्रवर विज्ञान उज्ज्वला दीपिका। ऋषिप्रवराणां यद् विज्ञानं वर्तते आधुनिकविज्ञान विज्ञानादपि विशिष्टं यद् विज्ञानं तत् उज्ज्वला दीपिका, तस्य प्रकाशनदीपिका संस्कृतभाषा। दौर्बल्यस्य निवारिणी, सर्वेषां दौर्बल्यमस्ति तर्हि संस्कृतं पठतु, भवान् दौर्बलः भवति। अतः संस्कृतपठनेन दौर्बल्यं निवार्यते। पुरोहिताः बहवः सन्ति इदानीं काले, अशक्ताः पुरोहिताः पञ्चमन्त्रान् पठित्वा जगतः नमस्कारं प्राप्नुवन्ति। अतः संस्कृतमहिमा तादृशी। भगवद्गीतां केवलं मद्वत् एतत् श्मश्रु धृत्वा वस्त्रं धारयित्वा पञ्चगीताश्लोकान् पठति, महाधनं सम्पादयति। अतः अभवत् समाप्यते। दौर्बल्यस्य निवारिणी सकल विश्वाराध्य सुज्ञानिनी। सकल विश्वाराध्य ज्ञानं कुत्र अस्ति इत्युक्ते संस्कृते एव वर्तते। अतः या सम्मान्य जनान्तराल विहृतिः, ये सम्मान्याः इति वयं मन्यामहे, तेषाम् अन्तर्हृदये संस्कृतभाषा विहारं करोति। या श्रव्यसारस्वता, सर्वेपि श्रव्यसारस्वताः भाषाः न सन्ति, केवलं संस्कृतभाषा एका एव श्रव्यसारस्वता। इतरभाषासु श्रव्यसारस्वतं भवति, अश्राव्यसारस्वतमपि भवति, किन्तु संस्कृते तिट्टु नास्ति, संस्कृते ओट्टु नास्ति, संस्कृते क्रोधः अपि संस्कारं करोति, संस्कृते सन्तोषः अपि संस्कारं जनयति। अतः सर्वं साहित्यं श्रव्यं साहित्यं संस्कृते अस्ति इति कृत्वा भाषानः परमादृता भवतु, भाषा सा परमादृता भवतु नः। संस्कारकृत धीमतां बुद्धिमतामपि संस्कारं जनयति। बुद्धिहीनानां संस्कारं कथमपि जनयति, बुद्धिमतामपि संस्कारं जनयति। निरन्तरं संस्कारकारिणी, अत एव संस्कृतम् इति महोदयवचनेन अहमत्र परिसमापयामि। क्षम्यतां विलम्बभाषणार्थम् इति विज्ञापनम्। ఇప్పటి వరకు సంస్కృత ప్రవాహాన్ని మనం ప్రవాహంలో మునిగిపోయాం. సడన్గా ఒక్కసారిగా ఆగిపోయింది. వారి మాటలు వినగానే ఒక శ్లోకం గుర్తొచ్చింది. జ్వాల లాగా అది ప్రజ్వలిస్తూ ఉన్న ఒక శ్లోకం. అంతర్జ్వాలా స్వరూపస్య శివస్య బహిరాకృతిం వందే మహిషతాం దేవీం విద్వజ్జిహ్వాగ్రనర్తకీం. విద్వజ్జిహ్వాగ్రనర్తకి ఇప్పుడు మనకు దర్శనమిచ్చింది ఆ సరస్వతి అమ్మవారు. వారికి నమస్కారం చేస్తున్నాను. ఇంత గొప్ప సందేశం ఇచ్చారు. నేను సంస్కృత ఆంధ్ర కళాశాలలో చదువుకొని దాదాపు 50 సంవత్సరాలైంది. నాకు అప్పుడు చదువుకున్న సంస్కృతాన్ని మర్చిపోవడం దురదృష్టంగా భావిస్తున్నాను. గొప్ప పండితుల దగ్గర చదువుకున్నాం. శ్రీభాష్య విజయసాది గారు సంస్కృత ప్రచారిణి పరిషత్ అని ఒకటి పెట్టారు. పాఠాలు చెప్పారు, వ్యవహారంలో సంస్కృతాన్ని ఎట్లా మాట్లాడాలి అని రాసినాం. 6 నెలలు చదువుకున్నాం. చాలామంది ప్రొఫెసర్లు కూడా వచ్చి కూర్చున్నారు. తర్వాత దాని అనుస్యూతి లేకపోవడం చేత మర్చిపోవడం అయిపోయింది. కాకపోతే పూర్వజన్మలాగా గుర్తొస్తూ ఉంటుంది మాకు. ఇప్పుడు మళ్ళీ నేర్చుకోవాలనే ఆసక్తిని
కలిగించినటువంటి డాక్టర్ దోర్బల ప్రభాకర్ శర్మ గారికి కృతజ్ఞత తెలియజేస్తూ